अथ पञ्चविंशोऽध्यायः मैत्रेय उवाच इति सन्दिश्य भगवान् बार्हिषदैरभिपूजितः पश्यतां राजपुत्राणां तत्रैवान्तर्ददे हरः रुद्रगीतं भगवदः स्तोत्रं सर्वे प्रचेतसः जपन्तस्ते तपस्ते पुः वर्षाणामयुतं जले प्राचीनबर्हिषं क्षत्तः कर्मस्वासक्तमानसं नारदोऽध्यात्मतत्त्वज्ञः कृपालुः प्रत्यबोधयत् श्रेयस्त्वं कथमद्राजन् कर्मणात्मन ईहसे दुःखहानिः सुखावाप्तिः श्रेयस्तन्नेह चेष्यते राजोवाच न जानामि महाभाग परं कर्मापविद्धदीः ब्रूहि मे विमलं ज्ञानं येन मुच्येय कर्मभिः गृहेषु कूटधर्मेषु पुत्रदारधनार्थदीः न परं निन्दते मूढो ब्राह्म्यन् संसारवर्त्मसु नारद उवाच भो भोः प्रजापते राजन् पशून् पश्य त्वयाध्वरे संज्ञापितान् जीवसङ्घान् निर्गृणेन सहस्रशः एते त्वं सम्प्रतीक्षन्ते स्मरन्तो वैशसं तव सम्परेतमयः कूटैः छिन्दन्त्युत्थितमन्यवाः अत्र ते कथयिष्येमुम् इतिहासं पुरातनं पुरञ्जनस्य चरितं निबोधगदतो मम आसीत् पुरञ्जनो नाम राजा राजन् बृहच्छ्रवाः तस्याविज्ञातनामासीत् सखा विज्ञातचेष्टितः सोन्वेषमाणः शरणं बभ्राम पृथिवीं प्रभुः नानुरूपं यदा विन्दत् अभूत् स विमना इव न साधु मे नेता सर्वाः भूतले यावतिः पुरः कामान् कामयमानोऽसौ तस्य तस्योपपत्तये स एकदा हिमवतो दक्षिणेष्वथसानुषु ददर्श नवभिर्द्वार्भिः पुरं लक्षितलक्षणां प्राकारो पवनाट्टाल परिकैरक्षतोरणैः स्वर्णरूप्याय सैशृङ्गैः सङ्कुलां सर्वतो गृहैः नीलस्फटिकवैदुर्यमुक्तामरकतारुणैः तृप्तहर्म्यस्थलीं दीप्तां श्रिया भोगवतीमिव सभाचत्वररत्याभिः आक्रीडायतनापणैः चैत्यध्वजपताकाभिः युक्तां विद्रुमवेदिभिः पुर्यास्तु बाह्योपवने दिव्यद्रुमलताकुले न तद्विहङ्गालिकुलकोलाहलजलाशये हिमनिर्जरविप्रुष्मत् कुसुमाकरवायुना चलत्प्रवालविटप नलिनीतटसम्पदि नानारण्यमृगव्रातैः अनाबाधे मुनिव्रतैः आहूतं मन्यते पान्थो यत्र कोकिलकूजितैः यदृच्छयागतं तत्र ददर्श प्रमदोत्तमां वृत्यैर्दशभिरायान्तीम् एकैकशतनायकैः पञ्चशीर्षाहिना गुप्तां प्रतीहारेण सर्वतः अन्वेषमाणां वृषभम् अप्रौढां कामरूपिणीं सुनासां सुदतीं बालां सुकपोलां वराननां समविन्यस्तकर्णाभ्यां बिभ्रतीं कुण्डलश्रियं विशङ्गनीवीं शुश्रोणीं श्यामां कनकमेखलां पद्भ्यां कोणद्भ्यां चलतीं नूपुरैर्देवतामिव स्तनो व्यञ्जितकैशोरौ समवृत्तौ निरन्तरौ वस्त्रान्तेन निगूहन्तीं व्रीडया गजगामिनीं तामाहललितं वीरः सव्रीडस्मितशोभनां स्निग्धेनापाङ्गपुङ्खेन स्पृष्टः प्रेमोद्भ्रमद्ब्रुवा का त्वं कञ्जपलाशाक्षी कस्यासीह कुतः सती इमामुपपुरीं भीरु किं चिकीर्षसि शंस मे क एतेऽनुपता ह्येते एकादशमहाभटाः एतावालना सुब्रू कोऽयं ते हिः पुरःसरः त्वं ह्रीर्भवान्यस्य तवाग्रमापतिं विचिन्वति किं मुनिवद्रहोवने त्वदङ्घ्रिकामाप्तसमस्तकामं क्व पद्मकोशः पतितः कराग्रात् नासां वरोर्वन्यतमा भुवि स्पृक पुरीमिमां वीरवरेण साकम् अर्हस्य लङ्कर्तुमदभ्रकर्मणा लोकं परं श्रीरिव यज्ञपुंसा यदेशमापाङ्गविखण्डितेन्द्रियं सव्रीडभावस्मितविभ्रमद्ब्रुवा तयोपसृष्टो भगवान् मनोभवः प्रभादते तानुगृहाणशोभने त्वदाननं सुब्रुसुतारलोचनं व्यालम्बिनीलालकवृन्दसंवृतम् उन्नीय मे दर्शय वल्गुवाचकं यद्व्रीडयानाभिमुखं शुचिस्मिते नारद उवाच इत्थं पुरञ्जनं नारी याचमानमधीरवत्
अभ्यनन्दततं वीरं हसन्ति वीरमोहिता न विदामवयं सम्यक् कर्तारं पुरुषर्षभ आत्मनश्च परस्यापि गोत्रं नाम चेत्कृतं इहाद्य सन्तमात्मानं विदामन ततः परं येनेयं निर्मिता वीरपुरी शरणमात्मनः एते सखायः सख्यो मे नरा नार्यश्च मानद सुप्तायां मयि जागर्ति नागोऽयं पालयन् पुरीं दिष्ट्यागतोऽसि भद्रं ते ग्राम्यान् कामानभीप्ससे उद्वहिष्यामि तांस्तेऽहं स्वबन्धुभिररिन्दम इमां त्वमधितिष्ठस्व पुरीं नवमुखीं विभो मयोपनीतान् गृह्णानः कामभोगान् शतं समाः कं नु त्वदन्यं रमये ह्यरतिज्ञमकोविदम् असंपरायाभिमुखम् अश्वस्तनविदं पशुं धर्मो ह्यर्थार्थकामो च प्रजानन्तोऽमृतं यशः लोका विशोका विरजाः यान्न केवलिनो विदुः पितृदेवर्षिमर्त्यानां भूतानामात्मनश्च क्षेम्यं वदन्ति शरणं भवेस्मिन् निगृहाशमः का नाम वीरविख्यातं वदान्यं प्रियदर्शनं न वृणीत प्रियं प्राप्तं मादृशी त्वादृशं पतिं कस्या मनस्ते भुवि भोगि भोगयोः स्त्रिया न सज्जद्भुजयोर्महाभुज यो नाथ वर्गादिमलं गृणोद्धत स्मितावलोकेन चरत्यपोहितुं नारद उवाच इति तौ दम्पती तत्र समुद्य समयं मितः तां प्रविश्य पुरीं राजन् मुमुदा ते शतं समाः उपगीयमानो ललितं तत्र तत्र च गायकैः क्रीडन् परिवृतस्त्रीभिः हृदिनीमाविशच्छुचौ सप्तोपरि कृताद्वारः पुरस्तस्यास्तु द्वे अधः पृथग्विषयगत्यर्थं तस्याम्यः कश्चनेश्वरः पञ्चद्वारस्तु पौरस्त्या दक्षिणैका ततोत्तरा पश्चिमे द्वे अमूषां ते नामानि नृपवर्णये खद्योताविर्मुखी च प्राक् द्वारा वेकत्र निर्मिते विभ्राजितं जनपदं याति ताभ्यां द्युमत्सकः नलिनी नालिनी च प्राक् द्वारा वेकत्र निर्मिते अवधूतसकस्ताभ्यां विषयं याति सौरभं मुख्यानां पुरस्ताद्वाः तयापन बहूदनो विषयो याति पुरराट् रसज्ञविपणान्वितः पितृहूर्नृपुर्याद्वाः दक्षिणेन पुरञ्जनः राष्ट्रं दक्षिणपञ्चालं याति श्रुतधरान्वितः देवहूर्नाम पुर्याद्वाः उत्तरेण पुरञ्जनः राष्ट्रमुत्तरपञ्चालं याति श्रुतधरान्वितः आसुरीनाम पश्चाद्वाः तया याति पुरञ्जनः ग्रामकं नाम विषयं दुर्मदेन समन्वितः निरृतिर्नाम पश्चाद्वाः तया याति पुरञ्जनः वैशसं नाम विषयं लुब्धकेन समन्वितः अन्धावमीषां पौराणां निर्वाक्पेशस्कृतावुभौ अक्षण्वतामधिपतिः ताभ्यां याति करोति च स यर्ह्यन्तः पुरगतो विशूचीन समन्वितः मोहं प्रसादं हर्षं वा याति जायात्मजोद्भवम् एवं कर्मसु संसक्तः कामात्मा वञ्चितो बुधः महिषी यद्यदीहेत तत्तदेवान्ववर्तत क्वचित् पिबन्त्यां पिबति मदिरां मदविह्वलः अश्नन्त्यां क्वचिदश्नाति जक्षत्यां सह जक्षीति क्वचित् गायति गायन्त्यां रुदत्यां रुदति क्वचित् क्वचित् हसन्त्यां हसति जल्पन्त्याम् अनुजल्पति क्वचित् धावति धावन्त्यां तिष्ठन्त्याम् अनुतिष्ठति अनुशेते शयानायाम् अन्वास्ते क्वचिदासतीं क्वचित् शृणोति शृण्वन्त्यां पश्यन्त्याम् अनुपश्यति क्वचित् जिघ्रति जिघ्रन्त्यां स्पृशन्त्यां स्पृशति क्वचित् क्वचिच्च शोचतीं जायाम् अनुशोचति दीनवत् अनुहृष्यति हृष्यन्त्यां मुदितामनुमोदते विप्रलब्धो महिष्यैवं सर्वप्रकृतिवञ्चितः नेच्छन्ननुकरोत्यज्ञः क्लैभ्यात् क्रीडामृगो यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्दे पुरञ्जनोपाख्याने पञ्चविंशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिकाजीवनस्मरणं गोविन्दा गोविन्द प्रेमिकेन्द्रसद्गुरुनाथमहाराज की जय।